अथातोऽङ्गविभागं शारीरं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः शिरोऽन्तराधिर्द्वौ बाहू सक्थिनीति समासतः षडङ्गमङ्गं प्रत्यङ्गं तस्याक्षिहृदयादिकं शब्दस्पर्शश्च रूपञ्च रसो गन्धः क्रमाद्गुणाः खानिलाग्न्यभ्भुवाम् एकगुणवृद्ध्यन्वयः परे तत्र खानिदेहेऽस्मिन् श्रोत्रं शब्दो विविक्तता वातात् स्पर्शत्वगुच्छ्वासा वह्नेर्दृग्रूपपक्तयः आप्याजिह्वारसक्लेदाघ्राणगन्धास्थिपार्थिवम् मृद्वत्रमात्रजं रक्तमांसमज्जगुदादिकम् पैतृकं तु स्थिरं शुक्रधमन्यस्थिकचादिकम् चैतनं चित्तमक्षाणि नानायोनिषु जन्म च सात्म्यजन्त्वायुरारोग्यमनालस्यं प्रभाबलम् रसजं वपुषो जन्म वृत्तिरवृद्धिरलोलता सात्विकं शौचमास्तिक्यं शुक्लधर्मरुचिर्मतिः राजसं बहुभाषित्वं मानकृद्दम्भमत्सरम् तामसं भयमज्ञानं निद्रालस्यं विषादिता इति भूतमयो देहस्तत्र सप्तत्वचोऽसृजः पच्यमानात् प्रजायन्ते क्षीरात् सन्तानिका इव धात्वाशयान्तरक्लेदो विपक्वस्वं स्वमूष्मणा क्लेश्मस्नाइव पराच्छन्नः कलाख्यः काष्ठसारवत् सप्तचाधारा रक्तस्याद्यः क्रमात् परे कफामपित्तपक्वायो वायोर्मूत्रस्य च स्मृताः गर्भाशयोष्टमस्त्रीणां पित्तपक्वाशयान्तरे कोष्ठाङ्गानि स्थितान्येषु हृदयं क्लोमफुफ्फुसम् यकृत्प्लीहोन्दुकं वृक्कौ नाभिडिम्भान्त्रपस्तयः दशजीवितधामानि शिरोरसनबन्धनम् कण्ठोऽस्रं हृदयन्नाभिर्बस्तिः शुक्रौजसी गुदम् जालानि कण्डराश्चाङ्गे पृथक् षोडश निर्दिशेत् कूर्चाः सप्तसीवन्यो मेढ्रजिह्वा शिरोगताः शस्त्रेण ताः परिहरेच्चतस्रो मांसरज्जवः चतुर्दशास्थिसङ्गोताः सीमन्ताद्विगुणा नव अस्नाशतानि षष्टिस्त्रीणि दन्तनखैः सह धन्वन्तरिस्तु त्रीण्याः सन्धीनाञ्च शतद्वयम् दशोत्तरं सहस्रे द्वे निजगादात्रिनन्दनः नाम्नान्नवशती पञ्चपुंसां पेशीशतानि तु अधिका विंशतिस्त्रीणां योनिस्तनसमाश्रिताः दशमूलशिरा हृत्स्थास्ताः सर्वं सर्वतो वपुः रसात्मकं वहन्त्योजस्निबद्धं हि चेष्टितम् स्थूलमूलाः सुसूक्ष्माग्राः पत्ररेखाप्रतानवत् भिद्यन्ते तास्ततः सप्तशतन्यासां भवन्ति तु तत्रैकैकञ्च शाखायां शतं तस्मिन्न वेधयेत् शिराञ्जालन्धरान्नाम तिस्रश्चाभ्यन्तराश्रिताः श्विगुणाः श्रोण्यान् तासान् द्वे तु वङ्क्षणे द्वे कटिकतरुणे शस्त्रेणाष्टौ स्पृशेन्नताः पार्श्वयै षोडशैकैकामूर्ध्वगां वर्जयेत्तयोः द्वादशगणाः पृष्ठे पृष्ठवंशस्य पार्श्वयोः द्वे तत्रोध्वगामिन्यौ न शस्त्रेण परामृशेत् पृष्ठवज्जठरे तासां मेहनस्योपरि स्थिते रोमराजीमुभयतो द्वे द्वे शस्त्रेण न स्पृशेत् चत्वारिंशदुरस्यासां चतुर्दश न वेधयेत् स्तनरोहिततन्मूलहृदये तु पृथग्द्वयम् अपस्तम्भाख्ययोरेकान् तथा पालापयोरपि पृष्ठवत्तासान्नीले मन्ये कृकाटिके विधुरे मातृकाश्चाष्टौ षोडशेति परित्यजेत् हन्वोः षोडशतासान् द्वे सन्धिबन्धनकर्मणि जिह्वायां हनुवत्तासामधो द्वे रसबोधने द्वे च वाचः प्रवर्तिन्यौ नासायां चतुरुत्तरा विंशतिर्गन्धवेदिन्यौ तासामेकाञ्च तालुगाम् षट्पञ्चाशन्नयनयोर्निमेषोन्मेषकर्मणि द्वे अपाङ्गयोर्द्वे च तासां षडिति वर्जयेत् नासानेत्राश्रिता षष्टिर्ललाटे स्थपनीश्रिताम् तत्त्वैका तथा वर्तौ चतस्रश्च कचान्तगाः सप्तैवं वर्जयेत्तासां कर्णयोः षोडशात्र तु द्वे शब्दबोधने शङ्खौ शिरास्ता एव चाश्रिताः
द्वेषङ्खसन्धिगे तासां मूर्ध्नि 12 तत्र तु एकैकां पृथगुत्क्षेपसीमन्ताधिपतिस्थिताम् इत्यवेद्यविभागार्थं प्रत्यङ्गं वर्णितास्सिराः अवेद्यास्तत्र कार्स्नेन देहेष्टानवतिस्तथा ग्रथिताः क्षुद्रावक्राः सन्धिषु चाश्रिताः शतानां सप्तानां पादोस्रं वहते पृथक् वातपित्तकफैर्जुष्टं शुद्धं चैवं स्थितामलाः शरीरमनुगृह्णन्ति पीडयन्त्यन्यथा पुनः श्यावारुणाः सूक्ष्माः पूर्णरिक्ताः क्षणात्सिराः प्रस्पन्दिन्यश्च वातास्रं वहन्ते पित्तशोणितम् परशोष्णाः शीघ्रवाहिन्यो नीलपीताः कफं पुनः निग्धाः स्थिराः शीताः संसृष्टं लिङ्गसङ्करे गूढाः समस्थिताः स्निग्धा रोहिण्यः शुद्धशोणितम् धमन्योनाभिसम्बद्धा 20 ताभिः परिवृतानाभिश्चक्रनाभिरिवारकैः ताभिश्चोर्ध्वमधस्तिर्यग्देहो यमनुगृह्यते स्रोतांसि नासिके कर्णौ नेत्रे पाय्वास्यमेहनम् तनौ रक्तपथश्चेति नारीणामधिकं त्रयम् जीवितायतनान्यन्तस्रोतांस्याहुस्त्रयोदश प्राणधातुमलाभोन्नवाहीनि अहितसेवनात् तानि दुष्टानि रोगाय विशुद्धानि सुखाय च स्वधातुसमवर्णानि वृत्तस्थूलान्यणूनि च स्रोतांसि दीर्घाण्याकृत्या प्रतानसदृशानि च आहारश्च विहारश्च यस्याद्दोषगुणैः समः धातुभिर्विगुणो यश्च स्रोतसां सप्रदूषकः अतिप्रवृत्तिः सङ्गो वा शिराणां ग्रन्थयोऽपि वा विमार्गतो वा गमनं स्रोतसां दुष्टिलक्षणम् बिसानामिव सूक्ष्माणि दूरं प्रविसृतानि च द्वाराणि स्रोतसां देहे रसोयैरुपचीयते व्यधेतु स्रोतसां मोहकं पाध्मानवमिज्वराः प्रलापशूलविण्मूत्ररोधा मरणमेव वा स्रोतो विद्धमतो वैद्यः प्रत्याख्याय प्रसाधयेत् उद्धृत्य शल्यं यत्नेन सद्यः क्षतविधानतः अन्नस्य पक्ता पित्तन्तु पाचकाख्यं पुरेरितम् दोषधातुमलादीनामूष्मेत्यात्रेयशासनम् तदधिष्ठानमन्नस्य ग्रहणाद्ग्रहणीमता सैव धन्वन्तरिमते कलापित्तधराह्वया आयुरारोग्यवीरुजो भूतधात्वग्निपुष्टये स्थिता पक्वाशयद्वारि भुक्तमार्गार्गलेव सा भुक्तमामाशयेरुद्ध्वा सा विपाच्य नयत्यधः बलवत्यबलात्त्वन्नमाममेव विमुञ्चति ग्रहण्या बलमग्निर्हि स चापि ग्रहणीबलः दूषिते ज्ञावतो दुष्टा ग्रहणीरोगकारिणी यदन्नन्देहधात्वोजो बलवर्णादिपोषणम् तत्राग्निर्हेतुराहारान्नह्यपक्वाद्रसादयः अन्नं कालेभ्यवृतं कोष्ठं प्राणानिलाहृतम् द्रवैर्विभिन्नसङ्घातन्नीतं स्नेहेन मार्द्वम् सन्धुक्षितः समानेन पचत्यामाशयस्थितम् औदर्योऽग्निर्यथा बाह्यस्थालिस्थन्तोयतण्डुलम् आदौ षड्रसमप्यन्नं मधुरीभूतमीरयेत् फेनीभूतं कफं यातं विदाहादं लतां ततः पित्तमामाशयात् कुर्याच्यवमानञ्च्युतं पुनः अग्निना शोषितं पक्वं पिण्डितं कटुमारुतम् भौमाप्याग्नेयवायव्याः पञ्चोष्माणः सनाभसाः पञ्चाहारगुणान् स्वान् पार्थिवादीन् पचन्त्यनु यथा स्वन्ते च पुष्णन्ति पक्वा भूतगुणान् पृथक् पार्थिवानेव शेषाः शेषांश्च देहगान् किट्टं सारश्च तत्पक्वमन्नं सम्भवति द्विधा तत्राच्छं किट्टमन्नस्य मूत्रं विद्याद्धनं शकृत् सारस्तु सप्तभिर्भूयो यथा स्वं पच्यतेऽग्निभिः रसाद्रक्तं ततो मांसं मांसान्मेदस्ततोऽस्थि च मज्जा ततः शुक्रं शुक्राद्गर्भः प्रजायते कफः पित्तं मलाह्खेषु प्रस्वेदो नखरोम च स्नेहोक्षित्वग्विषामोजो धातूनां क्रमशो मलाः प्रसादकिट्टौ धातूनां पाकादेवं द्विधच्छतः
परस्परोपसंस्तम्भाद्धातुस्नेहपरम्परा केचिदाहुरहोरात्राच्छाडहादपरे परे मासेन याति शुक्रत्वमन्नं पाकक्रमादिभिः सन्तता भोज्यधातूनां परिवृत्तिस्तु चक्रवत् वृष्यादीनि प्रभावेण सद्यः शुक्रादिकुर्वते प्रायः करोत्यहोरात्रात् कर्माण्यदपि भेषजम् व्यानेन रसधातुर्हि विक्षेपोचितकर्मणा युगत्पसर्वतोजस्रन्देहे विक्षिप्यते सदा क्षिप्यमाणः खवैगुण्याद्रसः सज्जति यत्र सः तस्मिन् विकारं कुरुते खे वर्षमिवतो यदः दोषाणामपि चैवं स्यादेकदेशप्रकोपणम् अन्नभौतिकधात्वग्निकर्मेति परिभाषितम् अन्नस्य पक्ता सर्वेषां पक्तॄणामधिको मतः तन्मूलास्ते हि तद्वृद्धिक्षयवृद्धिक्षयात्मकाः तस्मात्तं विधिवद्युक्तैरन्नपानेन्धनैर्हितैः पालयेत्प्रयतस्तस्य स्थितौ ह्यायुर्बलस्थितिः समः समाने स्थानस्थे विषमोऽग्निर्विमार्गगे पित्ताभिमूर्चिते तीक्ष्णो मन्दोऽस्मिन् कफपीडिते समोऽग्निर्विषमस्तीक्ष्णो मन्दश्चैवं चतुर्विधः यः पचेत् सम्यगेवान्नं भुक्तं म्यक् समस्त्वसौ विषमो सम्यगप्याशु सम्यग्वापि चिरात् पचेत् तीक्ष्णो वह्निः पचेच्चीघ्रमसम्यगपि भोजनम् मन्दस्तु सम्यगप्यन्नमुपयुक्तं चिरात् पचेत् कृत्वास्य शोषाटोपान्त्रकूजनाध्मानगौरवम् सहजं कालजं युक्तिकृतं देहबलं त्रिधा तत्र सत्त्वशरीरोत्थं प्राकृतं सहजं बलम् वयस्कृतमृतोत्थं च कालजं युक्तिजं पुनः विहाराहारजनितं तथोर्जस्करयोगजम् देशोऽल्पवारिद्रुनगोजाङ्गलस्वल्परोगदः आनूपो विपरीतोऽस्मात् समः साधारणस्मृतः मज्जमेदोवसामूत्रपित्तश्लेष्मशकृन्त्यसृक् रसो जलं च देहेऽस्मिन्नेकैकाञ्जलिवर्धितम् पृथक् स्वप्रसृतं प्रोक्तमोजो मस्तिष्करेतसां द्वावञ्जलीतुस्तन्यस्य चत्वारो रजसस्त्रियाः समधातोरिदं मानं विद्याद्वृद्धिक्षयावतः शुक्रासृग्गर्भिणी भोज्यचेष्टा गर्भाशयर्तुषु यस्याद्दोषोऽधिकस्तेन प्रकृतिः सप्तधोदिता विभुत्वादाशुकारित्वाद्वलित्वादन्यकोपनात् स्वातन्त्र्याद्बहुरोगत्वाद्दोषाणां प्रवलोनिलः प्रायोत एव पवनाध्युषिता मनुष्या दोषात्मका स्फुटितधूसरकेशगात्राः शीतद्विषश्चलधृतिस्मृतिबुद्धिचेष्टा सौहार्ददृष्टिगतयोतिबहुप्रलापाः अल्पवित्तबलजीवितनिद्राः सन्नसक्तचलजर्जरवाचः नास्तिका बहुभुजः सविलासा गीतहासमृगया कलिलोलाः मधुराम्लपटोष्णसात्म्यकाङ्क्षाः कृशदीर्घाकृतयः सशब्दयाताः न दृढा न जितेन्द्रिया न चार्या न च कान्तादयिता बहुप्रजा वा नेत्राणि चैषाङ्खरधूसराणि वृत्तान्यचारूणि मृतोपमानि उन्मीलितानीव भवन्ति सुप्ते शैलद्रुमांस्ते गगनं च यान्ति मत्सराद्मातास्तेनाः प्रोद्बद्धपिण्डिकाः श्वशृगालोष्ट्रगृध्राखुकाकानूकाश्च वातिकाः पित्तं वह्निर्वह्निजं वयदस्मात् पित्तोद्रिक्तस्तीक्ष्णतृष्णा बुभुक्षः गौरोष्णाङ्गस्ताम्रहस्ताङ्घ्रिवक्रः शूरोमानी पिङ्गकेशोऽल्परोमा दयितमाल्यविलेपनमण्डनः सुचरितः शुचिराश्रितवत्सलः विभवसाहसबुद्धिबलान्वितो भवति भीषु गतिर्द्विषतामपि मेधावी प्रशिथिलसन्धिबन्धमांसो नारीणामनभिमतोऽल्पशुक्रकामः आवासः पलिततरङ्गनीलिकानां भुङ्क्तेऽन्नं मधुरकषायतिक्तशीतम् घर्मद्वेषी स्वेदनः पूतिगन्धिर्भूर्युच्चारक्रोधपानाशनेर्षः तः पश्येत्कर्णिकारन् पलाशान् दिग्दाहोल्का विद्युदर्कानलांश्च तनूनि पिङ्गानि चलानि चैषान् तन्वल्पपक्ष्माणि हिमप्रियाणि
क्रोधेन मद्येन रवेश्च भासा रागं व्रजन्त्याशु विलोचनानि मध्यायुषो मध्यबलाः पण्डिताः क्लेशभीरवः व्याघ्रर्क्षकपिमार्जारयक्षानूकाश्च पैत्तिकाः सोमश्लेष्मलस्तेन सौम्यो गूढस्निग्धश्लिष्टसन्ध्यस्थिमांसः क्षुत्रुर्दुःखक्लेशघर्मैरतप्तो बुद्ध्या युक्तः सात्विकः सत्यसन्धः प्रियङ्गुदूर्वाशरकाण्डशस्त्रगोरोचना पद्मसुवर्णवर्णः प्रलम्बबाहुः पृथुपीनवक्षा महाललाटो घननीलकेशः मृद्वङ्गः समसु विभक्तचारुदेहो बह्नो जोरतिरसशुक्रपुत्रभृत्यः धर्मात्मा वदति न निष्ठुरं च जातु प्रच्छन्नं वहति दृढं चिरं च वैरम् समदद्विरदेन्द्रतुल्ययातो जलदाम्भोधिमृदङ्गसिंहघोषः स्मृतिमानभियोगवान् विनीतो न च बाल्येऽप्यतिरोदनो न लोलः तिक्तं कषायं कटुकोष्णरूक्षमल्पं स भुङ्क्ते बलवांस्तथापि रक्तान्तसुस्निग्धविशालदीर्घसुव्यक्तशुक्लासितपक्ष्मलाक्षः अल्पव्याहारक्रोधपानाशनेहः प्राज्यायुर्वित्तो दीर्घदर्शी वदान्यः श्राद्धो गम्भीरस्थूललक्षः क्षमावानार्यो निद्रालुर्दीर्घसूत्रः कृतज्ञः रुजुर्विपश्चित्सुभगः सुलज्जो भक्तो गुरूणां स्थिरसौहृदश्च स्वप्ने सपद्मान् सविहङ्गमालां स्तोयाशयान् पश्यति तो यदांश्च ब्रह्मरुद्रेन्द्रवरुणतार्क्ष्यहंसगजाधिपैः क्लेष्मप्रकृतयस्तुल्यास्तथा सिंहाश्वगो वृषैः प्रकृतिर्द्वयसर्वात्था द्वन्द्वसर्वगुणोदये शौचास्तिक्यादिभिश्चैवं गुणैर्गुणमयीर्वदेत् वयस्त्वा षोडशाद्वालं तत्र धात्विन्द्रियौजसाम् वृद्धिरासप्ततेर्मध्यं तत्रावृद्धिः परं क्षयः हस्तत्रयं सार्धं वपुः पात्रं सुखायुषोः न च यद्युक्तमुद्रिक्तैरष्टाभिर्निदितैर्निजैः अरोमशासितस्थूलदीर्घत्वैः सविपर्ययैः मृदवः सूक्ष्मानैकमूलाः स्थिराः कचाः ललाटमुन्नतं श्लिष्टशङ्खमर्धेन्दुसन्निभम् कर्णौ निचोन्नतौ पश्चान्महान्तौ श्लिष्टमांसलौ नेत्रे व्यक्तासितसिते सुबद्धघनपक्ष्मणी उन्नताग्रामहोच्छ्वासापि नर्जुर्नासिका समा ओष्ठौ रक्तावनुद्रुत्तौ महत्यौ नोल्बणे हनु घनादन्ता स्निग्धाश्लक्ष्णाः सिताः समाः जिह्वा रक्तायता तन्वी मांसलञ्चिबुकं महत् ग्रीवा ह्रस्वाघनावृत्ता स्कन्धा उन्नतपीवरौ उदरं दक्षिणावर्तगूढनाभिसमुन्नतम् तनुरक्तोन्नतनखं स्निग्धमाताम्रमांसलम् दीर्घाच्छिद्राङ्गुलिमहत्पाणिपादं प्रतिष्ठितम् गूढवंशं बृहत्पृष्ठं निगूढाः सन्धयो दृढाः धीरस्वरोऽनुनादी च वर्णस्निग्धस्थिरप्रभः स्वभाजं स्थिरं सत्त्वमविकारि विपत्स्वपि उत्तरोत्तरसुक्षेत्रं वपुर्गर्भादिनीरुजम् आयामज्ञानविज्ञानैर्वर्धमानं शनैः शुभम् इति सर्वगुणोपेते शरीरे शरदां शतम् आयुरैश्वर्यमिष्टाश्च सर्वे भावाः प्रतिष्ठिताः त्वग्रक्तादीनि सत्त्वान्तान्यज्ञान्यष्टौ यथोत्तरम् बलप्रमाणज्ञानार्थं साराण्युक्तानि देहिनाम् सारैरुपेतः सर्वैः स्यात्परं गौरवसंयुतः सर्वारम्भेषु चाशावान् सहिष्णुः सन्मतिस्थिरः अनुत्सेकमदैन्यं च सुखं दुःखं च सेवते सत्त्ववांस्तप्यमानस्तु राजसो नैव तामसः दानशीलदया सत्यब्रह्मचर्यकृतज्ञताः रसायनानि मैत्री च पुण्यायुर्वृद्धिकृद्गणः इति श्रीवैद्यपतिसिंहगुप्तसूनुः द्वितीये शारीरस्थानेऽङ्गविभागो नाम तृतीयोऽध्यायः।